प्रभवः प्रलयस्तथा मत्तः परतरन्नान्यत् किञ्चिदस्ति धनञ्जय मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव रसोऽयमप्सु कौन्तेय प्रभास्मि शशिसूर्ययोः प्रणतः सर्ववेदेषु शब्दः के पौरुषन्तुषु गण्डप्रतीव्रञ्च तेजश्चास्मि विभावसौ जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु बीजं मां सर्वभूतानां विप्रिपातः सनातनं बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहं बलं बलवताञ्चाहं कामरागविवर्जितं धर्मविरुद्धो भूतेषु कामोऽस्मि भरतर्षभ येनैव सात्विका भावा राजसास्तामसाश्च ये मत्त एवेति तान् विद्धि न त्वहन्तेषु ते मयि त्रिभिर्गुणैर्भावैर्येभिः सर्वमिदै जगत् मोहितन्नाभिजानाति मामव्यः परमव्ययं दैविहेषा गुणमयी मम माया दुरत्यया मामेव ये प्रपद्यन्ते मायामेता न तरन्ति ते न मां दुष्टनो मूढा प्रपद्यन्ते नराधमः मायायापहृतज्ञानाम् आसुरं भावमाश्रिताः चतुर्विधा भजन्ते मां जनाः सुकृतिनोऽर्जुन आर्तो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभ तेषां ज्ञानी नित्ययुक्ता एकभक्तिर्विशिष्यते प्रियो हि ज्ञानिनोऽन्यर्थम् अहं स च मम प्रियः उदारः सर्व एवैते ज्ञानी त्वात्मैव मे मतम् आस्थितः स हि युक्तात्मा मामेवानुत्तमां गतिं बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वमिति स महात्मा सुदुर्लभः कामैस्तैस्तैर्हुतज्ञानाः प्रपद्यन्तेऽन्यदेवताः तन्नियमास्तायां प्रकृत्या नियता स्वया यो यान्तनुं भक्तः श्रद्धयार्चितुमिच्छति तस्य चलां श्रद्धां तामेव विददाम्यहं सतया श्रद्धया युक्तस्तस्याराधनमीहते लभते च ततः कामान् मय्यैव विहितान् वितान् अन्तवत्तु फलं तेषां तद्भवत्यल्पमेधसां देवा यजो यान्ति मद्भक्ता यान्ति मामपि अव्यक्तं व्यक्तिमापन्नं मान्यन्ते मम बुद्धयः परं भावमजानन्तो मामव्ययमनुत्तमं नाहं प्रकाशः सर्वस्य योगमाया समावृतः मूढो यन्नाभिजानाति लोको मामजमव्ययं वेदाहं समतीतानि वर्तमानानि चार्जुन भविष्याणि च भूतानि मां तु वेद न कश्चन इच्छाद्वेषसमुत्थेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप येषां त्वन्तगतं पापै जनानां पुण्यकर्मणां त्वे द्वन्द्वमोहनिर्मुक्ता भजन्ते मां दृढवर्तः मोक्षाय मामश्रित्य यतन्ति ये ते ब्रह्म तद्विदुकृत्स्नम् अध्यात्मं कर्म चाखिलं साधिभूतादिदैवं मां साधियज्ञै च ये विदुः प्रायाणकालेऽपि च मां ते विदुर्युक्तचेतसः ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानविज्ञानयोगो नाम सप्तमोऽध्यायः। ओम श्रीकृष्णार्पणमस्तु।
अथ अष्टमोऽध्यायः। अर्जुन उवाच किं तद्ब्रह्म किम् अध्यात्मं किं कर्म पुरुषोत्तमम् अधिभूतं च किं प्रोक्तम् आदिदैवं किमच्युते अधियज्ञं कथं कोत्र देहेऽस्मिन् मधुसूदन प्रयाणकाले च कथं योऽसि नियात्मनवि। श्रीभगवान् उवाच अक्षरं ब्रह्म परमं स्वभावो अध्यात्ममुच्यते भूतभावो भवत्करो विसर्गः कर्मसङ्गितः अधिभूतं क्षरो भाव पुरुषाशादिदैवतम् अधियज्ञोऽहमेवात्र देहे देहभृतां वर अन्तकाले च मामेव स्मरन् मुक्त्वा कलेवरं यः प्रयाति स मद्भावं याति नास्त्रस्य संशय यं यं वापि स्मरन् भाव तजन्त्यन्ते कलेवरं तं तमेवैति कौन्तेय सदा तद्भावभावितः तस्मास्तु सर्वेषु कालेषु मां मनुस्मर युद्ध च मय्यर्पितमनोर्बुद्धि मार्मय वैश्यस्य संशय अभ्यासयोगयुक्तेन चेतसा नान्यगामिना परमं पुरुषं दिव्यं याति पार्थनुचिन्तयन् कविं पुराणां मनुषासितारा मनोरणीया स्मरेनुस्मरद्य सर्वस्य धातामरचिन्तय रूपं मादित्यवर्णं तमसः परास्त प्रयाणकाले मनसाचलेन भक्त्या युक्तो योगबलेन चैव भ्रुवोर्मध्ये प्राणमेवैश्य सम्यक् तं पुरुषः मुपैति दिव्यं यदक्षरं वेदविदो वदन्ति विशन्ति यद्यतयो वितरागः यदीक्षन्तो ब्रह्मचार्यचरन्ति तत्ते पदं सङ्ग्रहेण प्रवेक्ष्ये सर्वद्वाराणि संयम्यो मनोरुद्धिनिरुध्य च मूर्ध्याधायात्मनः प्राणमास्थितो योगधारणम् ओमेत्याक्षरं ब्रह्म व्यवहारं मान्मनुस्मरं यः प्रयाति तजन्देहं स याति परमां गतिम् अनन्याचेतः सततं यो मां स्मरति नित्यशः तस्याहं सुलभः पार्थ नित्ययुक्तस्य योगिनं मामुपेत्य पुनर्जन्म दुःखालयं शाश्वतं नान्पुवन्ति महात्मानः संसिद्धं परमां गतः नालोक पुनर्वाच अर्जुन मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते सहस्रायुगपर्यन्तं ब्रह्मणो विदु रात्रियुगसहस्रान्त अव्यक्तादव्यक्ताय सर्वा प्रभवन्त्यः रागमे रात्र्यगमे प्रलीयन्ते तत्रैव वाक्यस्य संज्ञके भूतग्रामः स यवयवं भूत्वा भूत्वा प्रलीयते रात्र्यगमे वशः पार्थ प्रभवत्यः रागमे परस्तास्नु भाव यः सर्वेषु भूतेषु नश्यस्तु न विनश्यति अव्यक्तोऽक्षर इत्युक्तः तस्मास्तु परमां गतिं यं प्राप्य न निर्वर्तन्ते तद्धाम परमं मम पुरुषः सः परपार्थ भक्त्या लभ्यस्त्वनन्यया यस्यान्तसानि भूतानि येन सर्वमिदं ततः यत्र काले त्वनावृत्तिं मां वृत्तिं चैव योगिनः प्रयाता यान्ति तं कालं वक्ष्यामि भरतवर्षभ अग्निज्योतिरः शुक्ल षण्मासायुत्तरायणं तत्र प्रयाति गच्छन्ति ब्रह्मोविदो जना धूमो रात्रिकृष्णकृष्ण षण्मासा दक्षिणायनं तत्र चन्द्रमास ज्योतिर्योगिर्प्राप्य निवर्तन्ते शुक्लकृष्णे गतियोते
जगतः श्वासते मते एकया मृत्तिं मन्यया व्यावर्तते पुनः नैति स्मृति पार्थ जानन्यो योगी मुश्रित कश्चन तस्मास्तु सर्वेषु कालेषु योगयुक्तो भवार्जुन वेदेषु यज्ञेषु तपसु चैव दानेषु यत्पुण्यफलं प्रतिष्ठम् अत्येति तत्सर्वमिदं विदत्वा योगिं परं स्थानमुपैति चाद्यम् ॐ तत्सदिदं श्रीमद्भगवद्गीता योगशास्त्रे श्रीकृष्ण संवादे अक्षरं ब्रह्मयोगे नामष्टोऽध्याय कृष्णा कृष्णा हरे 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 राम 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 हरे हरे Thank you, Prabhu. 9th chapter by Jayadatt Prabhu and the next 10th chapter by Yashoda Mataji. राजविद्या राजगुह्य योगः श्रीभगवानुवाच इदं तु ते गुह्यात्मामं प्रवक्ष्यायम् अनुसूयवे ज्ञानं विज्ञानसहितं यज् ज्ञात्वा मोक्ष्यसि शुभात् राजविद्या राजगुह्यं पवित्रमिदमुत्तमं प्रत्यक्षावगमं धर्म्यं सुसुखं कर्तुमव्ययम् अश्रद्धानपुरुषा धर्मस्य परन्तप आप्राप्य मां निवर्तन्ते मृत्युसंसारवर्त्मनि मया ततम् इदं सर्वं जगदव्यक्तमूर्तिना मत्स्थानि सर्वभूतानि न चाहं तेषु अवस्थितः न च मत्भूतानि पश्यामि योगमैश्वरं भूतभ्रनाच्च भूतस्थो महात्मा भूतभावनः यथाकाशस्थितो नित्यं वायु सर्वत्र गोमहान् तथा सर्वाणि भूतानि मत्स्थानीति उपधारय सर्वभूतानि कौन्तेय प्रकृतिं यान्ति नामिकं कल्पशये पुनश्चानि कल्पदौ अहम् कीर्तिं स्वावस्थाभ्य विसृजामि पुनः पुनः भूतग्राममिमां कृष्णम् अवश्यं प्रकृतेर्वशत् न च मम तानि कर्माणि निमदन्ति धनञ्जय उदासीनवदासीनाम् आसक्तं तेषु कर्मसु मया दीक्ष्येन प्रकृति सूयते सचराचरं हेतुनानेन कौन्तेय जगद्विपरिवर्तते अवजानाति मां मूढा मानुषीं तनुमाश्रितं परं भावम् अजन्तो मम भूताशेषं मोघकर्माणो मोघज्ञानविचेतसः राक्षसीं आसुरीं चैव प्रकृतिं मोहिनीं श्रिता महात्मानस्तु मां पार्थ दैवीं प्रकृतिम् आश्रितः भजन्त्यानन्यमनसो ज्ञात्वा भूतादिमव्ययं सततं कीर्तयन्तो मां यततन्तश्च दृढव्रता नमस्यन्तश्च मां भक्त्या नित्यायुक्त्या उपासते ज्ञानयज्ञेन चापि अन्ये याजन्तो मामुपासते एकत्वेन प्रकत्वेन बहुधा विश्वतो मुखम् अहं क्रतुरहं यज्ञ स्वादाम् अहम् अश्रुतम् मन्त्रोऽहम् अहमेवयम् अहम् अग्निरहं हुतं पिताहम् अस्य जगतो माता दाता पितामहः वेद्यं पवित्रम् ओंकार ऋक्समयजुरेव च हतिर्भार्ता प्रभु साक्षी निवासः शरणं सुहृत् प्रभावः प्रलयस्नं निदानं बीजमव्ययं तपामि अहं वर्षं निग्राण्युजामि च अमृतं चैव मृत्युश्च सदसच्चहमर्जुन त्रैविद्या मां सोमपाहुपुतस्पाप यज्ञेरिष्टा स्वगतिं प्रत्यन्ते
यान्ति पुण्यम् आशदे सुरेन्द्रलोकम् आश्नान्ति दिव्यान् दिवि देवभोगान् ते तं भुक्त्वा स्वर्गलोकं विशं पुण्यमर्ते गन्ति एवं त्रयी धर्मम् अनुप्रपन्न गतागतं कामकामलाभन्ते अनन्यश्चिन्तयन्तो मां ये जना पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहं येऽपि अन्यदेवता भक्ता यजन्ते श्रद्धयान्विता ये मां कौन्तेय याजन्ति व्यविधिपूर्वकम् अहं हि सर्वयज्ञानां भोक्ता च प्रभुरेव च न तु मामभिजानन्ति तात्वेनश्चायवन्ति ते यन्ति देवव्रता देवन् पित्रान् यन्ति पितृव्रता भूतानि यन्तभूतेज्य यान्ति मद्यजिनोऽपि मां पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तदहं भक्त्या उपारतम् अश्नामि प्रायतात्मनः यत्करोषि यद्दश्नसि यज्जुहोषि दादसि यत्तपस्यसि कौन्तेय तत्कुरुस्व मदर्पणं शुभाशुभफलेरेवं मोक्ष्यसि कर्मबन्धनीयं सन्न्यासयोगयुक्तात्मा विमुक्तो मामुपास्यसि समहं सर्वभूतेषु न मे द्वेषोऽस्ति न प्रिया ये भजन्ति तु मां भक्त्या मयि ते तेषु चापि हर्षं विचेतु स्वदुराचार भजते मामनन्यभाक् साधुरेव च मन्तव्य संयुग्व्यास्वितो हि स क्षिप्रं भवति भरत्मा स स्वशान्तिं निगच्छति कौन्तेया प्रतिजानी नामे भक्ता प्रणश्यति मां हि पार्थव्यपाश्रित्य येऽपि शुपापयोनयः स्त्रियो वैश्यशूद्रस्ते यान्ति परां गतिं किं पुनर्ब्राह्मणा पुण्या भक्ता राजसयस्तथा आनित्यं सुखं लोकम् इमं प्राप्य भजसवमां मम्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मम्मेव श्रेष्ठयुक्तवैवम् आत्मानं मत्परायणम् ॐ तत्सदिति श्रीमद्भगवद्गीता उपनिषत्सु व्यायोगं शास्त्रे श्रीकृष्णार्जुनसंवादे राजविद्या राजगुह्यं योग नमो नमो नमः ध्यायामि हरे कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्ण। अथ दशमोऽध्यायः। श्रीभगवानुवाच भूय एव महाभावो शृणु मे परमं वच यत्तेऽहं प्रीयमाणाय वक्ष्यामि हितकाम्यया न मे विदुषुरगणः प्रभावं न महाशय अहम् आधीर्य देवानां महर्षीणां च सर्वशः यो मामजमानादिं च वेत्ति लोकमहेश्वरम् असम्मूढसमर्थेषु सर्वपापैः प्रमुच्यते बुद्धिर्ज्ञानम् असम्मोहः क्षमा सत्यं दमाश्रमः सुखं दुःखं भवो भावो भवं च अभयं एव च अहिंसा समता तुष्टि तपोदानं यशो यशः भवन्ति भावभूतानां मत्तेव पृथग्विधः महर्षयः सप्त पूर्वे चत्वारो मानवस्तथा
मद्भावमानसा जाता यस्मिन् लोके एतां विभूतिं योगं च मां योति यो कल्पेन योगेन युज्यतेन नात्र संशया अहं सर्वस्वप्रभवो मत्तः सर्वं प्रवर्तते इति मत्वा भजन्ते मां भूतभावन्विता मच्चित्तमद्गता प्राणा बोधनां परस्परं कथयन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन मामुपयन्ति ते तेषामनुकं पार्थम् अहं ज्ञानचं तमः नाशयान्तात्मभावस्तो ज्ञानदीपेन भाव अर्जुनोवाच परं ब्रह्म परं धाम पवित्राणं भव पुरुषं शाश्वतं दिव्यं नादिदेवनाजं विभुम् अहुष्वां ऋषया सर्वे देवर्षिनारदस्तथा असितो देवलो व्यासः स्वयं चैव ब्रविष्य सर्वमेदमृतं मन्ये यन्मावादशि केशव न हि ते भगवान् व्यक्तिं विदुर्देव न दानव स्वयमेवात्मनात्मानं वेत्थत्वं पुरुषोत्तमा भूतभावन भूतेश देवदेव जगत्पते वक्तुं महर्ष्यसेन दिव्या आत्मभूत्यम् याभिर्विभुर्विलोकं नमस्त्वं विषयात्मश्रुते कथं वेद्यम् अहं योगिं त्वं सदा परिषन्त्यतिं केषु केषु च भावेषु चिन्त्योऽसि भगवान् मयं विशतारणयोगं विभूतिं च जनार्दना भूय कथय तृप्तिः शृणु मे नास्ति मे मृतम् श्रीभगवानुवाच हन्त ते कथयिष्यामि दिव्यहात्मविभूतय प्राधान्यथा कुरु श्रेष्ठा नास्त्यन्तो विस्तरस्य मे अहम् आत्मगुडाकेशा सर्वभूतस्य अहम् आदिश्च मध्यं च भूतानामहमेव च आदित्यनामहं विष्णु ज्योतिरंशुमान् मरीचिर्मरुतामस्मि नक्षत्राणामहं शशि वेदानां सामवेदोऽस्मि देवानामस्मि व्यासः इन्द्रियाणां मनश्चास्मि भूतानामस्मि चेतना रुद्राणां शङ्कराश्चास्मि वेत्तेषो यक्षराक्षसं वसूनां पावकाश्चास्मि मेरुर्शिखरिणामहं पुरुदोसानमुख्यं विद्धि वनस्पतिं सेनानामहं स्कन्दः सरसामस्मि सागरः महर्षिणां भृगुरहं गैरामस्मि एक अक्षरं यज्ञानां जपयज्ञोऽस्मि स्थावरं हिमालय अश्वत्थं सर्ववृक्षाणां देवर्षीणां च नारद गन्धर्वाणां चित्ररथः सिद्धानां कपिलो मुनिः उच्छैश्च सर्वविद्यानाम् अमृतं भवम् ऐरावतं गजेन्द्राणां नराणां च नराधिपम् आयुधनामहं वज्रं धेनूनामस्मि कामधुक् प्रज्ञानाश्चास्मि कन्दर्पा सर्पाणामस्मि वासुकी अनन्तशस्मि नागानां वर्णो यादसमहं पित्राणां अस्मि यमासमयात्माहं प्रह्लादश्चास्मि दैत्यानां कालकलयतामहं मृगाणां च मृगेन्द्रोऽहं विनते च पक्षिणां पवनातस्मि रामशस्त्रबृहन्नहं जशानां अक्षरश्चास्मि स्तोत्राणामस्मि जानवी
सर्गनामादिरनन्तश्च मध्यंश्चैव अर्जुन अध्यात्मविद्यानां वधमहम् अक्षराणामकारोऽस्मि द्वन्द्वसंक्षिप्तं च अहम् एवक्षकालो ध्वन्तरां विश्वतो मुखं मृत्युर्सर्वहरश्चाहमुद्भवश्च भविष्यतम् कीर्तिश्रीवाक्च नारीणां स्मृतिर्मेधधृति क्षमा व्रतसं तथा साम्नां गायत्री जन्मसमहं मासानां रागशेषोऽमि अमृतानां कुसुमाकरं द्युत्ताचलनमस्मि तेजस्तेजस्विनामहं जयोऽस्मि व्यासवायसु सत्यं सत्यं वतमहं ऋषीणां वासुदेवोऽस्मि पाण्डवानां धनञ्जय मुनीनामाप्यहमस्मि कवीनां कृष्णकवि द्वन्द्वोद्वयन्तस्मि नैत्रेयस्मि जयगशमयहरं मौनं चास्मि गुह्यं ज्ञानं ज्ञानं वतमहं यच्चापि सर्वभूतानां बीजं तत् अहम् अर्जुन न तत् अस्ति विना यत्सान्माया भूतचराचरं नातोऽस्ति मम दिव्यानां विभूतीनां प्रजापति प्रोक्तं विभूतिविस्तारो मयं यद् भूतिमत्सत्त्वा श्रीमादुर्जितमेव तत्तत् एव गच्छातं मम जेजोमश सम्भवम् अथ सबोधने किं ज्ञानते अर्जुन विस्तारभय एदं कृष्णैक्स्मिन् स्थितो जगत् ॐ तत्सति श्रीमन् भगवद्गीतास्तु उपनिषत्सु ब्रह्मविद्याय योगशास्त्रे श्रीकृष्णार्जुनसंवादे विभूतियोगो नाम दशमोऽध्याय हरे कृष्ण हरे कृष्ण हरे हरे अथ एकादशोऽध्यायः विश्वरूपदर्शनयोगः अर्जुन उवाच मदनुग्रहाय परमं गुह्यमध्यात्मसंज्ञितं यत्त्वयोक्तं वचस्तेन मोहोऽयं विगतो मम भवाप्ययो हि भूतानां श्रुतो विस्तरशो मया त्वत्थ कमलपत्राक्ष महात्म्यामपि चाव्ययम् एवमेतद्दथात्यत्वम् आत्मानं परमेश्वर द्रष्टुमिच्छामि ते रूपम् ऐश्वरं पुरुषोत्तम मन्यसे यदि तच्चक्यं मया द्रष्टुमिति प्रभो योगेश्वर ततो मे त्वं दर्शयात्मानमव्ययम् श्रीभगवानुवाच पश्य मे पार्थरूपाणि शतशोतसहस्रशः नानाविधानि दिव्यानि नावर्णाकृतानि च पश्यादित्यान् वसून् रुद्रान् अश्विनो मरुतस्तथा बहून्यदृष्टपूर्वाणि पश्याश्चर्याणि भारत इहैकस्तं जगत्कृत्स्नं पश्याद्य सचराचरं मम देहे गुडाकेश यच्चान्यद्द्रष्टुमिच्छसि न तु मां शक्यसे द्रष्टुम् अनेनैव स्वचक्षुषा दिव्यं ददामि ते चक्षु पश्य मे योगमैश्वरम् संजय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमैश्वरम् अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणं दिव्यानेकोद्यतायुधं दिव्यमाल्याम्बरधरं
दिव्यगन्धानुलेपनं सर्वाश्चर्यमयं देवम् अनन्तं विश्वतोमुखं दिवि सूर्यसहस्रस्य भवेद्युगपदुत्थिता यदि भासदृशी सा स्यात् भासस्तस्य महात्मनः तत्रैकस्तं जगत्कृष्णं प्रविभक्तमनेकदा अपश्यद्देवदेवस्य शरीरे पाण्डवस्तदा ततः स विस्मयाविष्टो हृष्टरोमा धनञ्जयः प्रणम्य शिरसा देवं कृताञ्जलिरभाषत अर्जुन उवाच पश्यामि देवांस्तव देवदेहे सर्वांस्तथा भूतविशेषसङ्घान् ब्रह्माणमीशं कमलासनस्थं ऋषींश्च सर्वानुरगाश्च दिव्यान् अनेकबाहोदरवक्त्रनेत्रं पश्यामि त्वां सर्वतोऽनन्तरूपं नान्तं न मध्यं न पुनस्तवादिं पश्यामि विश्वेश्वर विश्वरूप किरीटिनं गदिनं चक्रिणं च तेजोराशिं सर्वतो दीप्तिमन्तं पश्यामि त्वां दुर्निरीक्षं समन्तात् दीप्तानलार्कद्युतिमप्रमेयं त्वमक्षरं परमं वेदितव्यं त्वमस्य विश्वस्य परं निदानं त्वमव्ययः शाश्वतधर्मगोप्ता सनातनस्त्वं पुरुषो मतो मे अनादिं मध्यान्तमनन्तवीर्यम् अनन्तबाहुं शशिसूर्यनेत्रं पश्यामि त्वां दीप्तहुताशवक्त्रं स्वतेजसा विश्वमिदं तपन्तं द्यावा प्रतिह्योरिदमन्तरं हि व्याप्तं त्वयैकेन दिशश्च सर्वाः दृष्ट्वाद्भुतं रूपमुग्रं तवेदं लोकत्रयं प्रव्यतितं महात्मन् अमीहि त्वां सुरसङ्गा विशन्ति केचिद्भीता प्राञ्जलयो गृह्णन्ति स्वस्तीत्युक्त्वा महर्षिसिद्धसङ्घा स्तुवन्ति त्वां स्तुतिभिः पुष्कलाभिः वसवो ये च साध्या विश्वेश्विनो मरुतोश्च पाश्च गन्धर्वयक्षासुरसिद्धसङ्घा वीक्षन्ते त्वां विस्मिताश्चैव सर्वे रूपं महत्ते बहुवक्त्रनेत्रं महाबाहो बहुबाहोरुपादं बहूदरं बहुदंष्ट्राकरालं दंष्ट्वा लोका प्रव्यतितास्तमाहं नभस्पृशं दीप्तमनेकवर्णं व्यात्ताननं दीप्तविशालनेत्रं दृष्ट्वा हि त्वां प्रव्यतितान्तरात्मा धृतिं न विन्दामि शमं च विष्णो दंष्ट्राकरालानि च ते मुखानि दृष्ट्वैव कालानलसन्निभानि दिशो न जाने न लभे च शर्म प्रसीद देवेश जगन्निवास अमी च त्वां धृतराष्ट्रस्य पुत्रा सर्वे सहैवावनिपालसङ्घे भीष्मो द्रोणो सूतपुत्र सहास्मदीयैरपि योधमुखे वक्त्राणि ते त्वरमाणा विशन्ति दंष्ट्राकरालानि भयानकानि केचिद्विलग्ना दशनान्तरेषु सन्दृश्यन्ते चूर्णितैरुत्तमाङ्गै यथा नदीनां बहवोऽम्बुवेगा समुद्रमेवाभिमुखा द्रवन्ति तथा तवामि नरलोकवीरा विशन्ति वक्त्राण्यभिविज्वलन्ति यथा प्रदीप्तं ज्वलनं पतङ्गा विशन्ति नाशाय समृद्धवेगाः तथैव नाशाय विशन्ति लोका तवापि वक्त्राणि समृद्धवेगा लेलीयसे ग्रसमानसमन्तात् लोकान् समग्रान् वदनैर्ज्वलब्धि तेजोभिरापूर्य जगत्समग्रं भासस्तवोग्रा प्रतपन्ति विष्णो आख्याहि मे को भवानुग्ररूपो
नमोऽस्तु ते देववर विज्ञातुमिच्छामि भवन्त्यमाद्यं न हि प्रजानामि तव प्रवृत्तिं। श्रीभगवानुवाच कालोऽस्मि शोकक्षयकृत् प्रवृद्धो लोकान् समाहर्तुमिह प्रवृत्तः। ऋतेऽपि त्वां न भविष्यन्ति सर्वे एव स्थिता प्रत्यनीकेषु योधा। तस्मात् त्वमुत्तिष्ठ यशो लभस्व जित्वा शत्रून् भुङ्क्ष्व राज्यं समृद्धं। मय्यैवैते निहता पूर्वमेव निमित्तमात्रं भव सव्यसाचिन्। द्रोणं च भीष्मं च जयद्रथं च कर्णं तथान्यानपि वेदवीरान् मया हतांस्त्वं जहिमा व्यतिष्ठा युध्यस्व जेतासि रणे सपत्नान्। सञ्जय उवाच एतच्छ्रुत्वा वचनं केशवस्य कृताञ्जलिर्वेपवान् किरीटी। नमस्कृत्वा भूय एवाह कृष्णं स गद्गदं भीतभीतः प्रणम्य। अर्जुन उवाच स्थाने ऋषिकेश तव प्रकीर्त्या जगत्प्रहृष्यत्यनुरज्यते च। रक्षांसि भीतान् द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्घा। कस्माच्च तेन नरमेरन्महात्मन् करीयसे ब्रह्मणोऽप्यादिकर्त्रे। अनन्तदेवेश जगन्निवास त्वमक्षरं सदसत्तत्परं यत्। त्वमादिदेवः पुरुषः पुराण त्वमस्य विश्वस्य परं निधानं। वेत्तासि वेद्यं च परं च धाम त्वया ततं विश्वमनन्तरूप। वायुर्मोऽग्निर्वरुणः शशाङ्क प्रजापतिस्त्वं प्रपितामहश्च। नमो नमोऽस्तेऽस्तु सहस्रकृत्वा पुनश्च भूयोऽपि नमो नमस्ते। नमः पुरस्तादत पृष्ठतस्ते नमोऽस्तु ते सर्वत एव सर्व। अनन्तवीर्यामितविक्रमस्त्वं सर्वं समाप्नोषि ततोऽसि सर्व। सकेति मत्वा प्रसभं यदुक्तं हे कृष्ण हे यादव हे सकेति। अजानता महिमानं तवेदं मया प्रमादात् प्रणयेन वापि। यच्चावहासार्थमसत्क्रतोऽसि विहारशय्यासनभोजनेषु। एकोत्व्याप्यच्युत तत्समक्षं ततः क्षामये त्वामहमप्रमेयं। पितासि लोकस्य चराचरस्य त्वमस्य पूज्यस्य गुरुर्गरीयान्। न तत्समत्सभ्यधिको कुतोऽन्यो लोकत्रयेऽप्यप्रतिमप्रभाव। तस्मात् प्रणम्य प्रणिधाय कायं प्रसादये त्वामहमीशमीड्यं। पितेव पुत्रस्य सखेव सख्यु प्रियप्रियार्यारसि देव सोढुम्। अदृष्टपूर्वं हृषितोऽस्मि दृष्ट्वा भयेन च प्रव्यथितं मनो मे। तदेव मे दर्शय देवरूपं प्रसीद देवेश जगन्निवास। किरीटिनं गदिनं चक्रहस्तम् इच्छामि त्वां द्रष्टुमहं तथैव। तेनैव रूपेण चतुर्भुजेन सहस्रबाहो भव विश्वमूर्ते। श्रीभगवानुवाच मया प्रसन्नेन तवार्जुनेदं रूपं परं दर्शितमात्मयोगात्। उमयं विश्वमनन्तमाद्यं यन्मे त्वदन्येन न द्रष्टुपूर्वं। न वेद यज्ञादयनेर्न दाने न च क्रियाभिर्न तपोभिरुग्रे। एवं रूपः शक्य अहं नृलोके द्रष्टुं त्वदन्येन कुरु प्रवीर। मा ते व्यथा मा च विमूढभावो दृष्ट्वा रूपं घोरमिदृङ्ममेदं। व्यपेतभिप्रीतमना पुनस्त्वं तदेव मे रूपमिदं प्रपश्य। सञ्जय उवाच इत्यर्जुनं वासुदेवस्ततोक्त्वा
स्वकं रूपं दर्शयामास भूयः आश्वासयामास च भीतमेनं भूत्वा पुनः सौम्यं वपुर्महात्मा अर्जुन उवाच दृष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन इदामस्मि संवृत्त सचेता प्रकृतिं गतः श्रीभगवानुवाच सुदुर्दर्शमिदं रूपं दृष्टवानसि यन्मम देवाप्यस्य रूपस्य नित्यं दर्शनकाङ्क्षिणः नाहं वेदेन तपसा न दानेन न चेज्जया शक्य एवं विदो दृष्टं दृष्टवानसि मां यथा भक्त्या त्वनन्यया शक्य अहमेव विदोऽर्जुनं ज्ञातुं द्रष्टुं च तत्त्वेन प्रवेष्टुं च परन्तप मत्कर्म कृतमत्परमो मद्भक्तसङ्गवर्जितः निर्वैरः सर्वभूतेषु यः स मामेति पाण्डव ॐ तत्सत् इति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे विश्वरूपदर्शनयोगो नाम एकादशोऽध्यायः। हरे कृष्णा हरे कृष्णा Devotional Service Chapter 12 एवं सततयुक्त अर्जुन उवाच एवं सततयुक्ता ये भक्तास्त्वां पर्युपासते ये चाप्य अक्षरम् अव्यक्तं तेषां के योगविद्यमा उवाच मय्यावेशमनो ये मा नित्ययुक्त उपस्तुते श्रद्धया परयोपेतास् ते मे युक्ततमा मताः ये त्वक्षरम् अनिर्दिश्यम् अव्यक्तं पर्युपासते सर्वत्र ब्रह्मचित्तं ध्रुवं सन्नियम्येन्द्रिय सर्वत्रं सर्वदोषसमुद्रते सर्वपुवन्मावेव सर्वभूतहिते रतः क्लेशोदितरतेषु अव्यक्तचेतसव अव्यक्तागिगतिर्दुःख दुःखदेवते कर्माणि कर्माणि मयि सन्न्यस्य मत्परा अनन्येनैव योगेन मातान्य उपस्तु